स्वकिङ्करावेदन स्वकिङ्करावेदन शङ्कितो यमः शङ्कितो यमः त्वदङ्घ्रिभक्तेषु त्वदङ्घ्रिभक्तेषु न गम्यतामिति न गम्यतामिति स्वगीयभृत्यान् स्वगीयभृत्यान् अशिशिक्षदुच्चकैः अशिशिक्षदुच्चकैः सदेव वातालय सदेव वातालय नाथ पाहि मां नाथ पाहि माम्. Now again let us repeat. स्वकिङ्करावेदन स्वकिङ्करावेदन शङ्कितो यमः शङ्कितो यमः त्वदङ्घ्रिभक्तेषु त्वदङ्घ्रिभक्तेषु न गम्यतामिति न गम्यतामिति स्वगीयभृत्यान् स्वगीयभृत्यान् अशिशिक्षदुच्चकैः अशिशिक्षदुच्चकैः सदेव वातालय सदेव वातालय नाथ पाहि मां नाथ पाहि माम्. Now let us sing line by line slowly. स्वकिङ्करावेदन शङ्कितो यमः स्वकिङ्करावेदन शङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्यान् अशिशिक्षदुच्चकैः स्वकीयभृत्यान् अशिशिक्षदुच्चकैः सदेव वातालय नाथ पाहि मां सदेव वातालय नाथ पाहि माम्. Now again let us sing line by line slowly. स्वकिङ्करावेदन शङ्कितो यमः स्वकिङ्करावेदन शङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्यान् अशिशिक्षदुच्चकैः स्वकीयभृत्यान् अशिशिक्षदुच्चकैः सदेव वातालय नाथ पाहि मां सदेव वातालय नाथ पाहि माम्. Now let us sing the full sloka slowly. स्वकिङ्करावेदन शङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्यान् अशिशिक्षदुच्चकैः सदेव वातालय नाथ पाहि माम्. Now again let us repeat the full sloka. स्वकिङ्करावेदन शङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्यान् अशिशिक्षदुच्चकैः सदेव वातालय नाथ पाहि माम्. Now let us practice how we should sing in the Parayanams. This version will be little bit faster, okay? स्वकिङ्करावेदन शङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्यान् अशिशिक्षदुच्चकैः सदेव वातालय नाथ पाहि मां
ಸರ್ವತ್ರ ಗೋವಿಂದನಾಮ ಸಂಕೀರ್ತನಂ ಗೋವಿಂದ ಗೋವಿಂದ. ಗುರುವಾಯೂರಪ್ಪ ಚರಣಂ.